राजाय नमः सर्वसिद्धिप्रदायकाय नमः कुमारगुरवे नमः ओं श्री महागणाधिपतये नमो नमः नानाविध परिमल पत्र पुष्पाणि समर्पयामि अक्षतान् समर्पयामि श्री महागणाधिपतये नमः రెండు అగరబత్తులు ముట్టించండి ओं वनस्पत्युद्भवैर्दिव्यैर्नानागन्धैः सुसंयुतः आघ्रेयः सर्वदेवानां धूपोऽयं प्रतिगृह्यताम् धूरसि धूर्वधूर्वन्तं धूर्वतन्योऽस्मान् धूर्वति तं धूर्वयं वयं धूर्वामस्त्वं देवानामसि ओं श्री महागणाधिपतये नमः धूपमाघ्रापयामि साज्यं त्रिवर्ति संयुक्तं वह्निना योजितं प्रियं गृहाण मङ्गलं दीपं त्रैलोक्यतिविरापः भक्त्या दीपं प्रयच्छामि देवाय परमात्मने त्राहिमान्नरकाद्घोरा दिव्यज्योतिर्नमोऽस्तु ते स्थापित साक्षात्